दस्तुताम विष्णुम कन्या विकरवाल केटवलसा दस्ता विराज वितामस्ते चक्रगलाच केट विषकाम चापम गुणम तर्जनी मिब्राण मणलात्मिकाम सिधराम दुर्गाम त्रिनेत्राम भजे पीण संस्थिता नमस्तस्य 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 नमो नमः लक्ष्मी जात वेदो महावः जात वेदो लक्ष्मी मनोभगामिनीम् विन्देयाम् कामत्वम् पुरुषाणाम् पद्मपुराम् रथमध्याम् हस्तिनाद प्रमोदिनीम् श्रियम् देवीमुपवये श्रीनाम् देवी सुसताम् काम् त्वद्विदाम् हिरण्यप्राकारामार्द्रा ज्वलन्तीम् तप्तां तर्पयन्तीम् पद्मेस्थिताम् पद्मवर्णाम् ताभ्योपवये श्रियम् चन्द्राम् प्रभातम् यथा ज्वलन्तीम् श्रियम् लोके देवजुष्टामुदाराम् तां पद्मनीमीम् शरणम् प्रपद्ये अलक्ष्मीर्मेण सदाम् त्वम् वृक्षोऽथ बिल्वः रसमलान्वितवसानुदन्तो मा अन्तराय शिवाय लक्ष्मी उपैतमाम् देव सदा कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिराट्रेऽस्मिन् कीर्तिमृत्युम् ददातु मे श्रुतिपादामलाम् ज्येष्ठामलक्ष्मीम् नाचयाम्यहम् अभूतिमसमृद्धिम् च सर्वान्नरुणतमे गृहात् गन्धद्वारान्धरादर्शाम् नित्यपुष्टाम् करीषिणीम् ईश्वरीम् सर्वभूतानाम् तामिहोपमये श्रियम् काममाकूतिम् वाच सत्यमसीमहि पशूनाम् रूपमन्त्रयाभूतामयि सम्भव कर्तम पिङ्गलाम् पद्ममालिनीम् चन्द्राम् हृणमयीम् लक्ष्मीम् जात वेदो महावः मालिनीम् सूर्याम् हिरण्मयीम् लक्ष्मीम् जात वेदो महावः राम आवह जात वेदो लक्ष्मी मनपगामिनीम् यस्याम् हिरण्यम् दास्योऽस्मान् विन्देयम् पुरुषा यः शुची प्रयतो भूत्वा जुह्यातज्यमन्वहम् शुक्रम् पञ्चदशर्चम् च श्रीकामः सततम् जपेत् ते लक्ष्मी च पत्न्या बहोरात्रे पार्थ्वेन क्राणिरूपमश्विनो तम् इर्णन्निकाणमम् इकाण सर्वलोकम् इकाण